अथ श्रीकूष्माण्डा स्तोत्रम्। सुरासं पूर्णकलशं रुधिराप्लुतमेव च दधाना हस्तपद्माभ्यां कूष्माण्डा शुभदास्तु मे। वन्दे वाञ्छितकामार्थं चन्द्रार्धकृतशेखरां सिंहारूढाम् अष्टभुजां कूष्माण्डां च यशस्विनीं भास्वरां भानुनिभाम् अनाहतस्थितां चतुर्थदुर्गां त्रिनेत्रां कमण्डलुचापबाणपद्मसुधाकलश चक्रगदाजपवटीधरां पटाम्बरपरिधानां कमनीयां मृदुहास्या नानालङ्कारभूषितां मञ्जीरहारकेयूरकिङ्किणी रत्नकुण्डलमण्डितां प्रफुल्लवदनां चारुचिबुकां कान्तकपोलां तुङ्गकुचां कोलाङ्गीं स्मेरमुखीं क्षीणकटिं निम्ननाभिं नितम्बनीं दुर्गतिनाशिनी त्वं हि दारिद्र्यादिविनाशिनी जयदा धनदा कूष्माण्डे प्रणमाम्यहम्। जगन्माता जगत्कर्त्री जगदाधाररूपिणी चराचरेश्वरी कूष्माण्डे प्रणमाम्यहम्। त्रैलोक्यसुन्दरी त्वं हि दुःखशोकनिवारिणी परमानन्दमयी कूष्माण्डे प्रणमाम्यहम्। सुरासं पूर्णकलशं रुधिराप्लुतमेव च दधाना हस्तपद्माभ्यां कूष्माण्डा शुभदास्तु मे। वन्दे वाञ्छितकामार्थं चन्द्रार्धकृतशेखरां सिंहारूढाम् अष्टभुजां कूष्माण्डां च यशस्विनीं भास्वरां भानुनिभाम् अनाहतस्थितां चतुर्थदुर्गां त्रिनेत्रां कमण्डलुचापबाणपद्मसुधाकलश चक्रगदाजपवटीधरां पटाम्बरपरिधानां कमनीयां मृदुहास्या नानालङ्कारभूषितां मञ्जीरहारकेयूरकिङ्किणी रत्नकुण्डलमण्डितां प्रफुल्लवदनां चारुचिबुकां कान्तकपोलां तुङ्गकुचां कोलाङ्गीं स्मेरमुखीं क्षीणकटिं निम्ननाभिं नितम्बनीं दुर्गतिनाशिनी त्वं हि दारिद्र्यादिविनाशिनी जयदा धनदा कूष्माण्डे प्रणमाम्यहम्। जगन्माता जगत्कर्त्री जगदाधाररूपिणी चराचरेश्वरी कूष्माण्डे प्रणमाम्यहम्। त्रैलोक्यसुन्दरी त्वं हि दुःखशोकनिवारिणी परमानन्दमयी कूष्माण्डे प्रणमाम्यहम्। सुरासं पूर्णकलशं रुधिराप्लुतमेव च दधाना हस्तपद्माभ्यां कूष्माण्डा शुभदास्तु मे। वन्दे वाञ्छितकामार्थं चन्द्रार्धकृतशेखरां सिंहारूढाम् अष्टभुजां कूष्माण्डां च यशस्विनीं भास्वरां भानुनिभाम् अनाहतस्थितां चतुर्थदुर्गां त्रिनेत्रां कमण्डलुचापबाणपद्मसुधाकलश चक्रगदाजपवटीधरां पटाम्बरपरिधानां कमनीयां मृदुहास्या नानालङ्कारभूषितां मञ्जीरहारकेयूरकिङ्किणी रत्नकुण्डलमण्डितां प्रफुल्लवदनां चारुचिबुकां कान्तकपोलां तुङ्गकुचां कोलाङ्गीं स्मेरमुखीं क्षीणकटिं निम्ननाभिं नितम्बनीं दुर्गतिनाशिनी त्वं हि दारिद्र्यादिविनाशिनी जयदा धनदा कूष्माण्डे प्रणमाम्यहम्। जगन्माता जगत्कर्त्री जगदाधाररूपिणी चराचरेश्वरी कूष्माण्डे प्रणमाम्यहम्। त्रैलोक्यसुन्दरी त्वं हि दुःखशोकनिवारिणी परमानन्दमयी कूष्माण्डे प्रणमाम्यहम्। सुरासम्पूर्णकलशं रुधिराप्लुतमेव च दधाना हस्तपद्माभ्यां कूष्माण्डा शुभदास्तु मे। वन्दे वाञ्छितकामार्थं चन्द्रार्धकृतशेखरां सिंहारूढाम् अष्टभुजां कूष्माण्डां च यशस्विनीं भास्वरां भानुनिभाम् अनाहतस्थितां चतुर्थदुर्गां त्रिनेत्रां कमण्डलुचापबाणपद्मसुधाकलश चक्रगदाजपवटीधरां पटाम्बरपरिधानां कमनीयां मृदुहास्या नानालङ्कारभूषितां मञ्जीरहारकेयूरकिङ्किणी रत्नकुण्डलमण्डितां प्रफुल्लवदनां चारुचिबुकां कान्तकपोलां तुङ्गकुचां कोलाङ्गीं स्मेरमुखीं क्षीणकटिं निम्ननाभिं नितम्बनीं दुर्गतिनाशिनी त्वं हि दारिद्र्यादिविनाशिनी जयदा धनदा कूष्माण्डे प्रणमाम्यहम्। जगन्माता जगत्कर्त्री जगदाधाररूपिणी चराचरेश्वरी कूष्माण्डे प्रणमाम्यहम्। त्रैलोक्यसुन्दरी त्वं हि दुःखशोकनिवारिणी परमानन्दमयी कूष्माण्डे प्रणमाम्यहम्। सुरासम्पूर्णकलशं रुधिराप्लुतमेव च दधाना हस्तपद्माभ्यां कूष्माण्डा शुभदास्तु मे। वन्दे वाञ्छितकामार्थं चन्द्रार्धकृतशेखरां सिंहारूढाम् अष्टभुजां कूष्माण्डां च यशस्विनीं भास्वरां भानुनिभाम् अनाहतस्थितां चतुर्थदुर्गां त्रिनेत्रां कमण्डलुचापबाणपद्मसुधाकलश चक्रगदाजपवटीधरां पटाम्बरपरिधानां कमनीयां मृदुहास्या नानालङ्कारभूषितां मञ्जीरहारकेयूरकिङ्किणी रत्नकुण्डलमण्डितां प्रफुल्लवदनां चारुचिबुकां कान्तकपोलां तुङ्गकुचां कोलाङ्गीं स्मेरमुखीं क्षीणकटिं निम्ननाभिं नितम्बनीं दुर्गतिनाशिनी त्वं हि दारिद्र्यादिविनाशिनी जयदा धनदा कूष्माण्डे प्रणमाम्यहम्। जगन्माता जगत्कर्त्री जगदाधाररूपिणी चराचरेश्वरी कूष्माण्डे प्रणमाम्यहम्। त्रैलोक्यसुन्दरी त्वं हि दुःखशोकनिवारिणी परमानन्दमयी कूष्माण्डे प्रणमाम्यहम्। सुरासम्पूर्णकलशं रुधिराप्लुतमेव च दधाना हस्तपद्माभ्यां कूष्माण्डा शुभदास्तु मे। वन्दे वाञ्छितकामार्थं चन्द्रार्धकृतशेखरां सिंहारूढाम् अष्टभुजां कूष्माण्डां च यशस्विनीं भास्वरां भानुनिभाम् अनाहतस्थितां चतुर्थदुर्गां त्रिनेत्रां कमण्डलुचापबाणपद्मसुधाकलश चक्रगदाजपवटीधरां पटाम्बरपरिधानां कमनीयां मृदुहास्या नानालङ्कारभूषितां मञ्जीरहारकेयूरकिङ्किणी रत्नकुण्डलमण्डितां प्रफुल्लवदनां चारुचिबुकां कान्तकपोलां तुङ्गकुचां कोलाङ्गीं स्मेरमुखीं क्षीणकटिं। निम्ननाभिं नितम्बनीं। दुर्गतिनाशिनी त्वं हि दारिद्र्यादिविनाशिनी। जयदा धनदा कूष्माण्डे प्रणमाम्यहम्। जगन्माता जगत्कर्त्री जगदाधाररूपिणी चराचरेश्वरी कूष्माण्डे प्रणमाम्यहम्। त्रैलोक्यसुन्दरी त्वं हि दुःखशोकनिवारिणी परमानन्दमयी कूष्माण्डे प्रणमाम्यहम्। सुरासम्पूर्णकलशं रुधिराप्लुतमेव च दधाना हस्तपद्माभ्यां कूष्माण्डा शुभदास्तु मे। वन्दे वाञ्छितकामार्थं चन्द्रार्धकृतशेखरां सिंहारूढाम् अष्टभुजां कूष्माण्डां च यशस्विनीं। भास्वरां भानुनिभाम् अनाहतस्थितां चतुर्थदुर्गां त्रिनेत्रां कमण्डलुचापबाणपद्मसुधाकलश चक्रगदाजपवटीधरां पटाम्बरपरिधानां कमनीयां मृदुहास्या नानालङ्कारभूषितां मञ्जीरहारकेयूरकिङ्किणी रत्नकुण्डलमण्डितां प्रफुल्लवदनां चारुचिबुकां कान्तकपोलां तुङ्गकुचां कोलाङ्गीं स्मेरमुखीं क्षीणकटिं निम्ननाभिं नितम्बनीं। दुर्गतिनाशिनी त्वं हि दारिद्र्यादिविनाशिनी। जयदा धनदा कूष्माण्डे प्रणमाम्यहम्। जगन्माता जगत्कर्त्री जगदाधाररूपिणी चराचरेश्वरी कूष्माण्डे प्रणमाम्यहम्। त्रैलोक्यसुन्दरी त्वं हि दुःखशोकनिवारिणी परमानन्दमयी कूष्माण्डे प्रणमाम्यहम्। सुरासम्पूर्णकलशं रुधिराप्लुतमेव च दधाना हस्तपद्माभ्यां कूष्माण्डा शुभदास्तु मे। वन्दे वाञ्छितकामार्थं चन्द्रार्धकृतशेखरां सिंहारूढाम् अष्टभुजां कूष्माण्डां च यशस्विनीं। भास्वरां भानुनिभाम् अनाहतस्थितां चतुर्थदुर्गां त्रिनेत्रां कमण्डलुचापबाणपद्मसुधाकलश चक्रगदाजपवटीधरां पटाम्बरपरिधानां कमनीयां मृदुहास्या नानालङ्कारभूषितां मञ्जीरहारकेयूरकिङ्किणी रत्नकुण्डलमण्डितां प्रफुल्लवदनां चारुचिबुकां कान्तकपोलां तुङ्गकुचां कोलाङ्गीं स्मेरमुखीं क्षीणकटिं निम्ननाभिं नितम्बनीं। दुर्गतिनाशिनी त्वं हि दारिद्र्यादिविनाशिनी। जयदा धनदा कूष्माण्डे प्रणमाम्यहम्। जगन्माता जगत्कर्त्री जगदाधाररूपिणी चराचरेश्वरी कूष्माण्डे प्रणमाम्यहम्। त्रैलोक्यसुन्दरी त्वं हि दुःखशोकनिवारिणी परमानन्दमयी कूष्माण्डे प्रणमाम्यहम्। सुरासम्पूर्णकलशं रुधिराप्लुतमेव च दधाना हस्तपद्माभ्यां कूष्माण्डा शुभदास्तु मे। वन्दे वाञ्छितकामार्थं चन्द्रार्धकृतशेखरां सिंहारूढाम् अष्टभुजां कूष्माण्डां च यशस्विनीं। भास्वरां भानुनिभाम् अनाहतस्थितां चतुर्थदुर्गां त्रिनेत्रां कमण्डलुचापबाणपद्मसुधाकलश चक्रगदाजपवटीधरां पटाम्बरपरिधानां कमनीयां मृदुहास्या नानालङ्कारभूषितां मञ्जीरहारकेयूरकिङ्किणी रत्नकुण्डलमण्डितां प्रफुल्लवदनां चारुचिबुकां कान्तकपोलां तुङ्गकुचां कोलाङ्गीं स्मेरमुखीं क्षीणकटिं निम्ननाभिं नितम्बनीं दुर्गतिनाशिनी त्वं हि दारिद्र्यादिविनाशिनी जयदा धनदा कूष्माण्डे प्रणमाम्यहम्। जगन्माता जगत्कर्त्री जगदाधाररूपिणी चराचरेश्वरी कूष्माण्डे प्रणमाम्यहम्। त्रैलोक्यसुन्दरी त्वं हि दुःखशोकनिवारिणी परमानन्दमयी कूष्माण्डे प्रणमाम्यहम्। सुरासम्पूर्णकलशं रुधिराप्लुतमेव च दधाना हस्तपद्माभ्यां कूष्माण्डा शुभदास्तु मे। वन्दे वाञ्छितकामार्थं चन्द्रार्धकृतशेखरां सिंहारूढाम् अष्टभुजां कूष्माण्डां च यशस्विनीं भास्वरां भानुनिभाम् अनाहतस्थितां चतुर्थदुर्गां त्रिनेत्रां कमण्डलुचापबाणपद्मसुधाकलश चक्रगदाजपवटीधरां पटाम्बरपरिधानां कमनीयां मृदुहास्या नानालङ्कारभूषितां मञ्जीरहारकेयूरकिङ्किणी रत्नकुण्डलमण्डितां प्रफुल्लवदनां चारुचिबुकां कान्तकपोलां तुङ्गकुचां कोलाङ्गीं स्मेरमुखीं क्षीणकटिं निम्ननाभिं नितम्बनीं दुर्गतिनाशिनी त्वं हि दारिद्र्यादिविनाशिनी जयदा धनदा कूष्माण्डे प्रणमाम्यहम्। जगन्माता जगत्कर्त्री जगदाधाररूपिणी चराचरेश्वरी कूष्माण्डे प्रणमाम्यहम्। त्रैलोक्यसुन्दरी त्वं हि दुःखशोकनिवारिणी परमानन्दमयी कूष्माण्डे प्रणमाम्यहम्। सुरासम्पूर्णकलशं रुधिराप्लुतमेव च दधाना हस्तपद्माभ्यां कूष्माण्डा शुभदास्तु मे। वन्दे वाञ्छितकामार्थं चन्द्रार्धकृतशेखरां सिंहारूढाम् अष्टभुजां कूष्माण्डां च यशस्विनीं भास्वरां भानुनिभाम् अनाहतस्थितां चतुर्थदुर्गां त्रिनेत्रां कमण्डलुचापबाणपद्मसुधाकलश चक्रगदाजपवटीधरां पटाम्बरपरिधानां कमनीयां मृदुहास्या नानालङ्कारभूषितां मञ्जीरहारकेयूरकिङ्किणी रत्नकुण्डलमण्डितां प्रफुल्लवदनां चारुचिबुकां कान्तकपोलां तुङ्गकुचां कोलाङ्गीं स्मेरमुखीं क्षीणकटिं निम्ननाभिं नितम्बनीं दुर्गतिनाशिनी त्वं हि दारिद्र्यादिविनाशिनी जयदा धनदा कूष्माण्डे प्रणमाम्यहम्। जगन्माता जगत्कर्त्री जगदाधाररूपिणी चराचरेश्वरी कूष्माण्डे प्रणमाम्यहम्। त्रैलोक्यसुन्दरी त्वं हि दुःखशोकनिवारिणी परमानन्दमयी कूष्माण्डे प्रणमाम्यहम्। सुरासम्पूर्णकलशं रुधिराप्लुतमेव च दधाना हस्तपद्माभ्यां कूष्माण्डा शुभदास्तु मे। वन्दे वाञ्छितकामार्थं चन्द्रार्धकृतशेखरां सिंहारूढाम् अष्टभुजां कूष्माण्डां च यशस्विनीं भास्वरां भानुनिभाम् अनाहतस्थितां चतुर्थदुर्गां त्रिनेत्रां कमण्डलुचापबाणपद्मसुधाकलश चक्रगदाजपवटीधरां पटाम्बरपरिधानां कमनीयां मृदुहास्या नानालङ्कारभूषितां मञ्जीरहारकेयूरकिङ्किणी रत्नकुण्डलमण्डितां प्रफुल्लवदनां चारुचिबुकां कान्तकपोलां तुङ्गकुचां कोलाङ्गीं स्मेरमुखीं क्षीणकटिं निम्ननाभिं नितम्बनीं दुर्गतिनाशिनी त्वं हि दारिद्र्यादिविनाशिनी जयदा धनदा कूष्माण्डे प्रणमाम्यहम्। जगन्माता जगत्कर्त्री जगदाधाररूपिणी चराचरेश्वरी कूष्माण्डे प्रणमाम्यहम्। त्रैलोक्यसुन्दरी त्वं हि दुःखशोकनिवारिणी परमानन्दमयी कूष्माण्डे प्रणमाम्यहम्। सुरासम्पूर्णकलशं रुधिराप्लुतमेव च दधाना हस्तपद्माभ्यां कूष्माण्डा शुभदास्तु मे। वन्दे वाञ्छितकामार्थं चन्द्रार्धकृतशेखरां सिंहारूढाम् अष्टभुजां कूष्माण्डां च यशस्विनीं भास्वरां भानुनिभाम् अनाहतस्थितां चतुर्थदुर्गां त्रिनेत्रां कमण्डलुचापबाणपद्मसुधाकलश चक्रगदाजपवटीधरां पटाम्बरपरिधानां कमनीयां मृदुहास्या नानालङ्कारभूषितां मञ्जीरहारकेयूरकिङ्किणी रत्नकुण्डलमण्डितां प्रफुल्लवदनां चारुचिबुकां कान्तकपोलां तुङ्गकुचां कोलाङ्गीं स्मेरमुखीं क्षीणकटिं निम्ननाभिं नितम्बनीं दुर्गतिनाशिनी त्वं हि दारिद्र्यादिविनाशिनी जयदा धनदा कूष्माण्डे प्रणमाम्यहम्। जगन्माता जगत्कर्त्री जगदाधाररूपिणी चराचरेश्वरी कूष्माण्डे प्रणमाम्यहम्। त्रैलोक्यसुन्दरी त्वं हि दुःखशोकनिवारिणी परमानन्दमयी कूष्माण्डे प्रणमाम्यहम्। सुरासम्पूर्णकलशं रुधिराप्लुतमेव च दधाना हस्तपद्माभ्यां कूष्माण्डा शुभदास्तु मे। वन्दे वाञ्छितकामार्थं चन्द्रार्धकृतशेखरां सिंहारूढाम् अष्टभुजां कूष्माण्डां च यशस्विनीं भास्वरां भानुनिभाम् अनाहतस्थितां चतुर्थदुर्गां त्रिनेत्रां कमण्डलुचापबाणपद्मसुधाकलश चक्रगदाजपवटीधरां पटाम्बरपरिधानां कमनीयां मृदुहास्या नानालङ्कारभूषितां मञ्जीरहारकेयूरकिङ्किणी रत्नकुण्डलमण्डितां प्रफुल्लवदनां चारुचिबुकां कान्तकपोलां तुङ्गकुचां कोलाङ्गीं स्मेरमुखीं क्षीणकटिं निम्ननाभिं नितम्बनीं दुर्गतिनाशिनी त्वं हि दारिद्र्यादिविनाशिनी जयदा धनदा कूष्माण्डे प्रणमाम्यहम्। जगन्माता जगत्कर्त्री जगदाधाररूपिणी चराचरेश्वरी कूष्माण्डे प्रणमाम्यहम्। त्रैलोक्यसुन्दरी त्वं हि दुःखशोकनिवारिणी परमानन्दमयी कूष्माण्डे प्रणमाम्यहम्। सुरासम्पूर्णकलशं रुधिराप्लुतमेव च दधाना हस्तपद्माभ्यां कूष्माण्डा शुभदास्तु मे। वन्दे वाञ्छितकामार्थं चन्द्रार्धकृतशेखरां सिंहारूढाम् अष्टभुजां कूष्माण्डां च यशस्विनीं भास्वरां भानुनिभाम् अनाहतस्थितां चतुर्थदुर्गां त्रिनेत्रां कमण्डलुचापबाणपद्मसुधाकलश चक्रगदाजपवटीधरां पटाम्बरपरिधानां कमनीयां मृदुहास्या नानालङ्कारभूषितां मञ्जीरहारकेयूरकिङ्किणी रत्नकुण्डलमण्डितां प्रफुल्लवदनां चारुचिबुकां कान्तकपोलां तुङ्गकुचां कोलाङ्गीं स्मेरमुखीं क्षीणकटिं निम्ननाभिं नितम्बनीं दुर्गतिनाशिनी त्वं हि दारिद्र्यादिविनाशिनी जयदा धनदा कूष्माण्डे प्रणमाम्यहं। जगन्माता जगत्कर्त्री जगदाधाररूपिणी चराचरेश्वरी कूष्माण्डे प्रणमाम्यहं। त्रैलोक्यसुन्दरी त्वं हि दुःखशोकनिवारिणी परमानन्दमयी कूष्माण्डे प्रणमाम्यहं। सुरासम्पूर्णकलशं रुधिराप्लुतमेव च दधाना हस्तपद्माभ्यां कूष्माण्डा शुभदास्तु मे। वन्दे वाञ्छितकामार्थं चन्द्रार्धकृतशेखरां सिंहारूढाम् अष्टभुजां कूष्माण्डां च यशस्विनीं भास्वरां भानुनिभाम् अनाहतस्थितां चतुर्थदुर्गां त्रिनेत्रां कमण्डलुचापबाणपद्मसुधाकलश चक्रगदाजपवटीधरां पटाम्बरपरिधानां कमनीयां मृदुहास्या नानालङ्कारभूषितां मञ्जीरहारकेयूरकिङ्किणी रत्नकुण्डलमण्डितां प्रफुल्लवदनां चारुचिबुकां कान्तकपोलां तुङ्गकुचां कोलाङ्गीं स्मेरमुखीं क्षीणकटिं निम्ननाभिं नितम्बनीं दुर्गतिनाशिनी त्वं हि दारिद्र्यादिविनाशिनी जयदा धनदा कूष्माण्डे प्रणमाम्यहं। जगन्माता जगत्कर्त्री जगदाधाररूपिणी चराचरेश्वरी कूष्माण्डे प्रणमाम्यहं। त्रैलोक्यसुन्दरी त्वं हि दुःखशोकनिवारिणी परमानन्दमयी कूष्माण्डे प्रणमाम्यहं। सुरासम्पूर्णकलशं रुधिराप्लुतमेव च दधाना हस्तपद्माभ्यां कूष्माण्डा शुभदास्तु मे। वन्दे वाञ्छितकामार्थं चन्द्रार्धकृतशेखरां सिंहारूढाम् अष्टभुजां कूष्माण्डां च यशस्विनीं भास्वरां भानुनिभाम् अनाहतस्थितां चतुर्थदुर्गां त्रिनेत्रां कमण्डलुचापबाणपद्मसुधाकलश चक्रगदाजपवटीधरां पटाम्बरपरिधानां कमनीयां मृदुहास्या नानालङ्कारभूषितां मञ्जीरहारकेयूरकिङ्किणी रत्नकुण्डलमण्डितां प्रफुल्लवदनां चारुचिबुकां कान्तकपोलां तुङ्गकुचां कोलाङ्गीं स्मेरमुखीं क्षीणकटिं निम्ननाभिं नितम्बनीं दुर्गतिनाशिनी त्वं हि दारिद्र्यादिविनाशिनी जयदा धनदा कूष्माण्डे प्रणमाम्यहं। जगन्माता जगत्कर्त्री जगदाधाररूपिणी चराचरेश्वरी कूष्माण्डे प्रणमाम्यहं। त्रैलोक्यसुन्दरी त्वं हि दुःखशोकनिवारिणी परमानन्दमयी कूष्माण्डे प्रणमाम्यहं। सुरासम्पूर्णकलशं रुधिराप्लुतमेव च दधाना हस्तपद्माभ्यां कूष्माण्डा शुभदास्तु मे। वन्दे वाञ्छितकामार्थं चन्द्रार्धकृतशेखरां सिंहारूढाम् अष्टभुजां कूष्माण्डां च यशस्विनीं। भास्वरां भानुनिभाम् अनाहतस्थितां चतुर्थदुर्गां त्रिनेत्रां कमण्डलुचापबाणपद्मसुधाकलश चक्रगदाजपवटीधरां। पटाम्बरपरिधानां कमनीयां मृदुहास्या नानालङ्कारभूषितां मञ्जीरहारकेयूरकिङ्किणी रत्नकुण्डलमण्डितां प्रफुल्लवदनां चारुचिबुकां कान्तकपोलां तुङ्गकुचां कोलाङ्गीं स्मेरमुखीं क्षीणकटिं निम्ननाभिं नितम्बनीं। दुर्गतिनाशिनी त्वं हि दारिद्र्यादिविनाशिनी जयदा धनदा कूष्माण्डे प्रणमाम्यहम्। जगन्माता जगत्कर्त्री जगदाधाररूपिणी चराचरेश्वरी कूष्माण्डे प्रणमाम्यहम्। त्रैलोक्यसुन्दरी त्वं हि दुःखशोकनिवारिणी परमानन्दमयी कूष्माण्डे प्रणमाम्यहम्। सुरासम्पूर्णकलशं रुधिराप्लुतमेव च दधाना हस्तपद्माभ्यां कूष्माण्डा शुभदास्तु मे। वन्दे वाञ्छितकामार्थं चन्द्रार्धकृतशेखरां सिंहारूढाम् अष्टभुजां कूष्माण्डां च यशस्विनीं। भास्वरां भानुनिभाम् अनाहतस्थितां चतुर्थदुर्गां त्रिनेत्रां कमण्डलुचापबाणपद्मसुधाकलश चक्रगदाजपवटीधरां। पटाम्बरपरिधानां कमनीयां मृदुहास्या नानालङ्कारभूषितां मञ्जीरहारकेयूरकिङ्किणी रत्नकुण्डलमण्डितां प्रफुल्लवदनां चारुचिबुकां कान्तकपोलां तुङ्गकुचां कोलाङ्गीं स्मेरमुखीं क्षीणकटिं निम्ननाभिं नितम्बनीं। दुर्गतिनाशिनी त्वं हि दारिद्र्यादिविनाशिनी जयदा धनदा कूष्माण्डे प्रणमाम्यहम्। जगन्माता जगत्कर्त्री जगदाधाररूपिणी चराचरेश्वरी कूष्माण्डे प्रणमाम्यहम्। त्रैलोक्यसुन्दरी त्वं हि दुःखशोकनिवारिणी परमानन्दमयी कूष्माण्डे प्रणमाम्यहम्। सुरासम्पूर्णकलशं रुधिराप्लुतमेव च दधाना हस्तपद्माभ्यां कूष्माण्डा शुभदास्तु मे। वन्दे वाञ्छितकामार्थं चन्द्रार्धकृतशेखरां सिंहारूढाम् अष्टभुजां कूष्माण्डां च यशस्विनीं। भास्वरां भानुनिभाम् अनाहतस्थितां चतुर्थदुर्गां त्रिनेत्रां कमण्डलुचापबाणपद्मसुधाकलश चक्रगदाजपवटीधरां। पटाम्बरपरिधानां कमनीयां मृदुहास्या नानालङ्कारभूषितां मञ्जीरहारकेयूरकिङ्किणी रत्नकुण्डलमण्डितां प्रफुल्लवदनां चारुचिबुकां कान्तकपोलां तुङ्गकुचां कोलाङ्गीं स्मेरमुखीं क्षीणकटिं निम्ननाभिं नितम्बनीं। दुर्गतिनाशिनी त्वं हि दारिद्र्यादिविनाशिनी जयदा धनदा कूष्माण्डे प्रणमाम्यहम्। जगन्माता जगत्कर्त्री जगदाधाररूपिणी चराचरेश्वरी कूष्माण्डे प्रणमाम्यहम्। त्रैलोक्यसुन्दरी त्वं हि। दुःखशोकनिवारिणि परमानन्दमयि कूष्माण्डे प्रणमाम्यहम्। सुरासम्पूर्णकलशं रुधिराप्लुतमेव च दधाना हस्तपद्माभ्यां कूष्माण्डा शुभदास्तु मे। वन्दे वाञ्छितकामार्थं चन्द्रार्धकृतशेखरां सिंहारूढाम् अष्टभुजां कूष्माण्डां च यशस्विनीं भास्वरां भानुनिभाम् अनाहतस्थितां चतुर्थदुर्गां त्रिनेत्रां कमण्डलुचापबाणपद्मसुधाकलश चक्रगदाजपवटीधरां पटाम्बरपरिधानां कमनीयां मृदुहास्या नानालङ्कारभूषितां मञ्जीरहारकेयूरकिङ्किणी रत्नकुण्डलमण्डितां प्रफुल्लवदनां चारुचिबुकां कान्तकपोलां तुङ्गकुचां कोलाङ्गीं स्मेरमुखीं क्षीणकटिं निम्ननाभिं नितम्बनीं दुर्गतिनाशिनी त्वं हि दारिद्र्यादिविनाशिनी जयदा धनदा कूष्माण्डे प्रणमाम्यहम्। जगन्माता जगत्कर्त्री जगदाधाररूपिणी चराचरेश्वरी कूष्माण्डे प्रणमाम्यहम्। त्रैलोक्यसुन्दरी त्वं हि दुःखशोकनिवारिणी परमानन्दमयी कूष्माण्डे प्रणमाम्यहम्।